ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 17 पाठः गतपाठः प्रवृत्तः। अस्मिन् 17 पाठे तत्र सर्वादौ वयं राजन् शब्दस्य षष्ठीविभक्तेः बहुवचने तत्र अल्लोपो नः इति बहिरङ्गतया असिद्धत्वात् न प्रवर्तते इति यः पूर्वपक्षः उपस्थापितः तस्य अस्माभिः समाधानं पठितं। तत्र उक्तं यथोद्देशपक्षे षाष्ठीं परिभाषां प्रति श्चुत्वस्य असिद्धतया अन्तरङ्गाभावे परिभाषायाः अप्रवृत्तेः इति। नाम परिभाषा तत्र न प्रवर्तते। असिद्धं बहिरङ्गमन्तरङ्गे इति। तर्हि श्चुत्वम् एव यदि नास्ति तर्हि तस्य अन्तरङ्गत्वेनापि किम्? अतः असिद्धं बहिरङ्गमन्तरङ्गे इत्यस्य अप्रवृत्त्या नाम इत्यस्याः परिभाषायाः असिद्धत्वात् अप्रवृत्त्या नाम एषा तु षाष्ठी भवति, षष्ठाध्याये भवति। तत्रैव अस्याः कार्यं त्रिपाद्याङ्गत्वकार्यं न सम्भवति। अतः शास्त्रापेक्षया बहिरङ्गस्य असिद्धत्वमत्र तादृशप्रसङ्गः एव अत्र न सम्भवति। अतः अल्लोपो नः इति भवत्येव। अल्लोपो नः इत्यस्य प्रवृत्तिः भवति यदि तर्हि श्चुत्वमपि निर्बाधं भवति, तत् अपि कर्तुं शक्यते। आम्, कार्यकालं संज्ञापरिभाषम् इत्यपि अस्ति कश्चन पक्षः। तत्र तथा चेत् षाष्ठी एषा परिभाषा त्रिपाद्यामपि प्रवर्तते, सर्वत्र प्रवर्तते। तथा चेत् अन्तरङ्गे श्चुत्वे कर्तव्ये बहिरङ्गम् अल्लोपो नः इति विधानम् असिद्धं स्यात्। तर्हि तद् यदि असिद्धं स्यात् तर्हि तु श्चुत्वाय अवसरः एव न स्यात्, यतः अकारेण व्यवधानं तत्र स्यात्। परन्तु क्व यथोद्देशं संज्ञापरिभाषं क्व च कार्यकालं संज्ञापरिभाषम् इति द्वयोः न्याययोः कस्य क्व प्रवृत्तिः इति चेत् अयं निर्णयस्तु लक्ष्यानुरोधपरः एव। यस्य पक्षस्य तत्र प्रवृत्त्या लक्ष्यसिद्धिः स एव पक्षः प्रवर्तनीयः। यस्य पक्षस्य प्रवृत्त्या लक्ष्यासिद्धिः अथवा अनिष्टलाभः सः पक्षः नैव प्रवर्तनीयः इति कृत्वा प्रकृते यथोद्देशं संज्ञापरिभाषम् इत्येव पक्षः स्वीक्रियते। इत्येव पक्षं स्वीकृत्य तत्र राज्ञः इति प्रयोगः साध्यते। ततः राज्ञः इति साधितं। ततः तृतीयाविभक्तेः एकवचने अपि राज्ञा इति रूपं साधितं। तदनन्तरं भ्यामादौ तावत् तत्र नलोपः असिद्धः भवतु, येन मध्ये नकारव्यवधानेन
तत्र सुपि च इत्यादयः विधयः न प्रवर्तेरन् अन्यथा रामाभ्याम् इतिवत् राजभ्यां राजाभ्याम् इत्यादीनि अनिष्टानि रूपाणि स्युः। राजभ्याम् इत्यादिषु स्थलेषु। समीचीनम्। अतः तदर्थं तत्र किमिति कर्तव्यम् इति चेत् असिद्धत्वं वक्तव्यं। परन्तु इदम् असिद्धत्वं तु सर्वत्र नापेक्षितम्। यतोहि राजाश्वः दण्ड्यश्वः इत्यादिषु तु न लोपः असिद्धः यदि स्यात् न लोपः प्रातिपदिकान्तस्य, तर्हि सवर्णदीर्घादीनि कार्याणि न स्युः। राजाश्वः इत्यत्र सवर्णदीर्घो न स्यात्। राज अश्व इत्येव सर्वदा प्रयोक्तव्यं स्यात्। दण्ड्यश्वः इत्यत्रापि सवर्णदीर्घो न स्यात्, क्षन्तव्यः, यण् न स्यात्। दण्डी अश्वः इत्येव समासेपि व्यवहर्तव्यं स्यात्। तत्तु अनिष्टम्। समासश्चेत् सन्धिकार्यमत्र अपेक्षितमेव। राजाश्वः दण्ड्यश्वः इत्येवमेव तत्र प्रयोगः अपेक्षितः एव। तर्हि सर्वत्रापि अत्र मर्यादा सुबद्धा भवतु। अपेक्षितस्थलेषु न लोपः असिद्धः भवतु, अनपेक्षितस्थलेषु न लोपः सिद्धः भवतु इत्येतदर्थं तत्र वचनम् आरब्धं न लोपः सुप्सर्संज्ञा तुग्विधिषु कृती इति। अस्य सूत्रस्य अर्थः कथं सम्भवति इति अस्माभिः गतपाठे विस्तरेण पठितम्। फलितः अर्थः तत्र सुविधौ स्वरविधौ संज्ञाविधौ कृति तुग्विधौ च न लोपः असिद्धः नान्यत्र राजाश्वः इत्यादौ इति एवं सूत्रार्थः तत्र अस्माभिः पठितः। तत्र सुविधिः स्वरविधिः संज्ञाविधिः तुग्विधिः इति सप्तम्यन्ततया यदृश्यते सूत्रार्थे सुविधौ स्वरविधौ तत्र सर्वत्र विधिः इति कथं सम्बध्यते इत्यपि अस्माभिः चर्चितं। द्वन्द्वादौ द्वन्द्वान्ते द्वन्द्वमध्ये श्रूयमाणं पदं प्रत्येकम् अपि सम्बध्यते इत्यादिकम्। तत्र च कः समासः? षष्ठीसमासः भवति। तत्र च षष्ठी कस्मिन्नर्थे इत्यादयः विषयाः अपि श्रुताः। कर्मणि षष्ठी आधिक्येन अस्माभिः तत्र पठिता। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। तत्र उक्तं पूर्वत्रासिद्धम् इत्येव सिद्धे अन्यनिवृत्तिफलकनियमार्थम् एतद् इत्याह नान्यत्रेति। तच्च मूले साक्षात् उक्तमेव नान्यत्र राजाश्वः इत्यादौ। अन्यत्र इत्येतद् उदाहृत्य दर्शयति राजाश्व इत्यादौ इति। आदिना दण्ड्यश्वः इत्यादि संग्रहः इति व्याख्यायाः इमाः एतावत्यः पङ्क्तयः अस्माभिः तत्र स्पष्टाः। समीचीनम्। एतावान् विषयः हलन्तपुल्लिङ्गप्रकरणस्य अस्य सप्तदशे पाठे प्रवृत्तः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्य अस्य अष्टादशः पाठः तत्र अस्माकं क्रमे भवति आरब्धः। किमग्रे उच्यते व्याख्यात्रा ग्रन्थकारेण वा अस्मिन् विषये अग्रे पठनीयं वर्तते। सम्यक् कथयति। अत्र सवर्णदीर्घयणादिविधीनां
सुबविद्याद्यनन्तर्भावात् तेषु कर्तव्येषु न लोपस्य असिद्धत्वाभावे सति नकारलोपस्य सत्वात् सवर्णदीर्घादिकं निर्बाधम् इति भावः। नाम क्व राजाश्वः दण्ड्यश्वः इत्यादिषु प्रयोगेषु। पुनः पश्यन्तु, अत्र नाम अत्र क्व राजाश्वः दण्ड्यश्वः इत्यादिषु प्रयोगेषु न लोपस्य उपसर्गज्ञातुकविधिषु इति विधौ ये परिगणिताः विधयः तान् विहाय अन्ये ये विधयः वर्तन्ते तेषु वा कथयति सवर्णदीर्घयणादिविधीनां सुविध्याद्यनन्तर्भावात्। अत्र नाम क्व वस्तुतः अत्र नाम इदं सूत्रं ततः तस्य उदाहरणेषु अपि अस्य अत्र इति शब्दस्य समन्वयनं भवितुमर्हति, परन्तु वस्तुतः अत्र नाम इदं सूत्रम् अस्मिन् सूत्रे कथयति सवर्णदीर्घयणादिविधीनां नाम सवर्णदीर्घयणादिविधयः ये वर्तन्ते सुविध्याद्यनन्तर्भावात् नाम सुविध्यादयः ये विधयः पठिताः सूत्रे सुविधिः स्वरविधिः संज्ञाविधिः कृतुतुक्विधिः तेषु क्वापि सवर्णदीर्घयणादयः विधयः नान्तर्भवन्ति खलु। आदिशब्देन तत्र पररूपं वा पूर्वरूपं वा एतादृशाः अन्येपि विधयः द्रष्टुं शक्यन्ते। कथयति सुविध्याद्यनन्तरभावात् तेषु कर्तव्येषु नाम ते तदेव दीर्घादयः सवर्णदीर्घादिषु विधिषु कर्तव्येषु न लोपस्य असिद्धत्वाभावे सति नाम न लोपः यदि असिद्धः स्यात् असिद्धत्वाभावे सति नकारलोपस्य सत्वात् एवं खलु नाम तेषु कर्तव्येषु नाम तदेव सवर्णदीर्घयणादिविधिषु कर्तव्येषु इति भावः खलु। न लोपस्य असिद्धत्वाभावे एवम् न लोपस्य यद् असिद्धत्वं वर्तते तस्य अभावे अर्थात् न लोपः असिद्धः न जातः वर्तते न लोपः सिद्धः एव अस्ति इत्यर्थः। अभावे सति नकारलोपस्य सत्वात् नाम तत्र नकारलोपः अस्त्येव तस्य नकारलोपस्य तत्र उपस्थितिः वर्तते एव। सवर्णदीर्घादिकं निर्बाधम् इति भावः नाम सवर्णदीर्घादिकं यद् वर्तते तन्निर्बाधं भवति। राजाश्वः दण्ड्यश्वः इति भवितुम् अर्हत्येव। कथयति प्रकृते नाम प्रकृते अस्माभिः यः शब्दः आरब्धः वर्तते विमर्शाय अथवा उदाहरणत्वेन राजभ्यां राजभ्यः इत्यत्र दीर्घादि न भवत्येव नाम तदेव सुपि च अतोभिस ऐस् बहुवचने झल्येत् न भवत्येव इत्याह अतः आह कथयति किम् इत्यसिद्धत्वादिति मूले पश्यन्तु। इत्यसिद्धत्वात् आत्वम् एत्वम् ऐस्त्वं च न मूले ऐस्त्व इत्यत्र मम ग्रन्थे अनुस्वारः लुप्तः वर्तते, भवतामपि यदि तथा अस्ति व ऐस्त्व एतस्मात् उपरि अनुस्वारं स्थापयन्तु। इत्यसिद्धत्वात् अत्वम् एत्वम् ऐस्त्वं च न इति उक्तवान्। समीचीनं पश्यन्तु तत्र सुपिपरतः दीर्घविधिः एवं खलु भ्यामादौ सुपिपरतः सुपि च इत्यनेन खलु विधीयते।
भिसः ऐसविधिः राजभिः इत्यत्र भिसः स्थाने ऐसविधिः भ्यसि एत्वविधिश्च एवं किल भसि बहुवचने झल्येत इति शुभाश्रयविधयः नाम एते सर्वेपि विधयः शुभाश्रयविधयः वर्तन्ते यत्र च नलोपः यः वर्तते सः असिद्धः भवति इत्युक्तं वर्तते एतेन सूत्रेण कथयति इति तेषु कर्तव्येषु नाम ते विधयः यदा कर्तव्याः वर्तन्ते परिसंख्याविधिलभ्य असिद्धत्वनिषेधाभावे नाम परिसंख्याविधिना लभ्यं यद् असिद्धत्वं तस्य असिद्धत्वस्य निषेधाभावे नाम तस्य असिद्धत्वस्य निषेधस्य अभावे असिद्धत्वस्य यः निषेधः वर्तते केन उच्यते पूर्वत्र असिद्धं न सिद्धम् असिद्धं तस्य भावः असिद्धत्वम् असिद्धत्वस्य निषेधस्य अभावे अर्थात् कोऽर्थः असिद्धत्वस्य निषेधस्य अभावः अर्थात् असिद्धत्वमेव असिद्धत्वस्य निषेधः यः वर्तते तस्य निषेधस्य अभावः अर्थात् असिद्धत्वमेव कथयति अभावे सति पूर्वत्र सिद्धम् इति नलोपस्य असिद्धत्वात् नलोपः यः जातः वर्तते तस्य असिद्धत्वम् अत्र भवति यथा पूर्वत्र सिद्धम् इत्यस्य नियामकम् इदं सूत्रम् तस्य अपेक्षितस्थलेषु प्रवृत्तिः अप्रवृत्तिः च इति उभयमपि एतेन सूत्रेण उच्यमानं वर्तते एवं खलु नलोपस्य असिद्धत्वात् न दीर्घादिकम् इत्यर्थः नाम दीर्घादिकम् अत्र न भवति इति एवं खलु नाम परिसंख्याविधिना इदं लभ्यते परिसंख्याविधौ तत्र नाम अपेक्षितानां परिगणनं कृत्वा अनपेक्षितानां वर्जनम् अपि ध्वनितं भवति एवं खलु तत्र विशेषेण मीमांसाशास्त्रे परिसंख्याविधिः तत्र उच्यते तत्र कस्मिंश्चित् विधौ कश्चन नियमः क्रियते तेन नियमेन तत्रैव कश्चन प्रतिषेधः परित्यागः अपि कस्यचित् ध्वनितः भवति उक्तः भवति तस्मिन्नेव विषये द्वित्राः पङ्क्तयः अग्रे प्रकृतप्रसङ्गेन संस्थाप्य अथवा प्रकृतप्रसङ्गेन योजयित्वा व्याख्यात्र उच्यमानः वर्तन्ते पश्यन्तु अग्रे वस्तुतस्तु अन्यनिवृत्तिफलकसिद्धविषयकविधित्वमेव नियमविधित्वम् इति नियमविधित्वं नाम कथं स्वीकर्तव्यं नियमविधित्वं नाम किं कथयति वस्तुतस्तु अन्यनिवृत्तिफलकसिद्धविषयकविधित्वमेव नाम अन्यस्य निवृत्तिः भवतु इति फलेन युक्तम् इति फलकसिद्धविषयकविधित्वमेव नियमविधित्वम् अर्थात् नियमः क्वचित् क्रियते किमर्थः सः नियमः क्रियते अन्यस्य निवृत्तिः भवतु अन्यस्य निवर्तनं भवतु इदमेव च परिसंख्यानम् यथा कथयति अत एव पञ्चपञ्चनखाः भक्ष्याः इत्यत्र पञ्चानां पञ्चनखप्राणिनां भक्षणनियमे तदितरेषां पञ्चनखानां भक्षणप्रतिषेधो गम्यते इति पस्पशाह्निके प्रपञ्चितम् तत्र भगवता पतञ्जलिना महाभाष्यकारेण व्याकरणस्य आरम्भे एव प्रस्तावनायामेव नाम पस्पशायामेव तत्र नाम एते साधवः वर्तन्ते एते प्रयोक्तव्याः शब्दाः
एतद्भिन्नाः ये वर्तन्ते, एतत् साधुकोटु येन प्रवर्तन्ते ते त्याज्याः, तेन व्यवहर्तव्याः इति तत्र परिसङ्ख्यानम् आदाय उक्तं वर्तते। किं पञ्चपञ्चनखाः भक्ष्याः यथा लोके दृश्यते। नाम ये नाम तत्र पञ्चनखाः नाम येषां प्राणिनां कुक्कुटादीनां पञ्चपञ्चनखाः भवन्ति ते एव भक्ष्याः, तेषामेव भक्षणं कर्तव्यम्। येषां तु ततः न्यूनाः वा ततोपि अधिकाः वा नखाः वर्तन्ते ते वर्ज्याः। तर्हि नखाः भक्ष्याः तदेव कथ्यते। इत्यत्र पञ्चनखप्राणिनां नाम पञ्चनखाः वर्तन्ते येषां प्राणिनां भक्षणनियमे नाम तेषामेव भक्षणं कर्तव्यं। तदितरेषां नाम येषां पञ्चनखाः न वर्तन्ते, न्यूनाः वा अधिकाः वा वर्तन्ते, पञ्चनखानां भक्षणप्रतिषेधः गम्यते, नाम तेषां भक्षणस्य निषेधः गम्यते इति पस्पशाह्निके प्रपञ्चितम्। मीमांसाशास्त्रे अपि इदम् उदाहरणं प्रसिद्धतया प्रदीयते। यद्यपि महाभाष्यस्य अयं विषयः, तथापि अत्र किञ्चित् वक्तुकामः अहम्। एतादृशपरिसङ्ख्यानविधौ इदं यत् उदाहरणं दत्तं तत्र इदमेव उदाहरणं भवति इति नास्ति। अन्यानि बहूनि उदाहरणानि भवितुम् अर्हन्ति। यथा न लोपः सुप्सर्वसंज्ञातौ विधिषु इत्यत्र उदाहरणमस्ति। कस्मिंश्चित् क्षेत्रे अन्यदपि भवितुम् अर्हति। यथा तत्र प्राणिनः आदाय एव इदं स्वीकर्तव्यमिति नास्ति। कस्मिंश्चित् ग्रामे बहुविधयः शालयः भवन्ति। शालयः अर्थात् शालिधान्यं, तण्डुलविशेषः रक्तवर्णीयः भवति, श्वेतवर्णीयः भवति, बभ्रुवर्णीयः भवति। तत्र वर्गविशेषाय नाम जनानां समूहविशेषः वर्तते, तस्य कृते उच्यते श्वेताः एव शालयः युष्माभिः भोज्याः नियमः क्रियते। तर्हि श्वेतेतरशालयः तत्र न भोज्याः इति तत्र परिसङ्ख्याबलात् सः निषेधोऽपि तत्र गम्यते। इदमेव परिसङ्ख्यानमित्यपि उच्यते। तर्हि महाभाष्यकारेण पञ्चपञ्चनखाः भक्ष्याः अथवा मीमांसायां पञ्चपञ्चनखाः भक्ष्याः तदितरे न भक्ष्याः इति एतादृशम् उदाहरणं यत् प्रदत्तं तद् उदाहरणं श्रुत्वा किम् एवं रीत्या परिसङ्ख्याविधेः बोधनाय यदुदाहरणं दत्तं तद् वस्तुतः उदाहरणम् एव वा अथवा काचित् शास्त्रसम्मता आज्ञा अनुज्ञा अपि वर्तते वा इति चेत् तथा नास्ति। अयम् अस्माकं कृते कश्चन नियमः अथवा आहारचर्या बोध्यमाना अस्ति इति नास्ति। इदं तु एकं निदर्शनं वर्तते। आम्, पतञ्जलेः समये अथवा जैमिनेः समये अपि मांसाहारिणः आसन्। तत्र पतञ्जलिरेव कथयति पस्पशायामेव तद्यथा अभक्ष्यो ग्राम्यकुक्कुटः भक्ष्यः वनकुक्कुटः। ग्रामस्य यः कुक्कुटः सः न खादनीयः, वनस्य यः वर्तते सः खादनीयः। तर्हि अस्य अयमर्थः नास्ति यत् अस्माभिरपि सः ग्राम्यकुक्कुटः त्याज्यः अथवा अन्यः भोक्तुं शक्यते। अस्माभिरपि पञ्चपञ्चनखाः एव खादनीयाः, अन्ये तु त्यक्तव्याः इति अस्माकं कृते
आहारचर्यायाः नियमबोधनं नास्ति, परन्तु शास्त्रे एतादृशाः निषेधाः नियमाः स्वीकर्तव्यं वर्ज्यम् इति एतादृशम् अन्यत् बहुविधं वर्तते। आम्, पतञ्जलेः समये जैमिनेः वा समये अथवा मीमांसाशास्त्रकारसमये अपि मांसाहारिणः आसन्। तेभ्यः मांसाहारिभ्यः अयं नियमः क्रियते, नाम तेषां समुदाये अयं नियमः क्रियते स्म, मांसाहारिणां समुदाये। अतः तेषु एतस्य नियमस्य प्रसिद्धिं पश्यता पतञ्जलिना अथवा जैमिनिना अथवा मीमांसायाम् एतादृशम् उदाहरणं परिसङ्ख्याविधिबोधनाय उक्तम्। परन्तु सः विधिः नास्ति, यतोहि अस्माकं वेदशास्त्रम् अस्माकं स्मृतिशास्त्रं तु मांसाहारस्य निषेधं करोति। एवं किल, सः तु एकः अधर्मः वर्तते। परप्राणिहिंसा प्राणिहिंसा अधर्मः वर्तते, सः तु कथञ्चिदपि धर्मः न भवितुम् अर्हति। अतः शास्त्रे एतादृशपङ्क्तीः दृष्ट्वा अस्माभिः न सुतरां तत्र पश्यन्तु, अस्माकं शास्त्रे तु मांसाहारप्रवृत्तिः अस्ति, दृश्यते, अथवा मांसाहाराय आदेशः दत्तः वर्तते। पञ्च एव नखाः भक्षयः, तदितरे ततोपि अधिकनखवन्तः न्यूननखवन्तो वा न भक्षयाः। अतः अस्माभिरपि तथैव आचरणीयं। न, तथा नास्ति। इदं तु तत्र निदर्शनम् एकं भवति। तर्हि पश्यन्तु, इदमेव परिसङ्ख्यानं न लोपस्सुपसर्वसंज्ञातो विधिषु इत्यत्रापि दृश्यते खलु। तर्हि केवल पञ्च नाम मांसाहारविषये एव प्राणिहिंसाविषये एव एतादृशं परिसङ्ख्यानं प्रवर्तते इति भवति वा इति नास्ति खलु। आम्, तद् निदर्शनत्वेन एकम् उक्तं, तथैव अस्माभिः सर्वत्र अन्यत्रापि तस्य अप्लिकेशन् कर्तुं शक्यते स्म, कर्तुं शक्यते। शास्त्रकारः तत्र स्वतन्त्रः, पतञ्जलिर्वा जैमिनी वा, यत्सः एतद्बोधनाय तादृशं लोके तत्समये प्रचलितं प्रसिद्धम् उदाहरणं तत् स्वीकृतवान्, अन्यथा तदपेक्षया अन्यदपि उदाहरणं सः स्वीकर्तुं शक्नोत्येव। यतोहि पतञ्जलिः अथवा जैमिनिः किं नाम तेषां समये मांसाहारी मानवः न जातः आसीत् इति तु नास्ति। मानवस्य क्रूरासु प्रवृत्तिषु अथवा दुष्टासु प्रवृत्तिषु अधर्मः, यत्र धर्मः अस्ति तत्र अधर्मोऽपि वर्तते। केचन मांसाहारः धर्मः, केचन अधर्मः इति तेषां बुद्धिविवेकानुसारं पश्यन्ति। परन्तु आत्मनः प्रतिकूलानि न परेषां समाचरेत् इति यः कथयति तस्य तु, इति यः हृदयेन आचरति तस्य तु मांसाहारः अधर्मः। अतः न, अत्र वस्तुतः अयं विषयः अतिरिक्ततया कुतः अत्र उच्यते यत् वयं ये प्रथमतया एतादृशं विषयं शृणुमः, शास्त्रेषु पश्यामः, तत्र अस्माभिः समन्वयनदृष्टिः अपेक्षिता वर्तते। एवं खलु। अपि च धार्मिकस्य एव पथः अनुसरणम् अपेक्ष्यते अस्माकं कृते, न तु तत्र आक्षेपः वा। पतञ्जलिः तु मांसाहारस्य तत्र वार्तां करोति, अतः इदं तु शास्त्रीयं वर्तते, कर्तव्यं, कारणीयं, तथा नास्ति। यतोहि निदर्शनाय केवलम् एतादृशानि उद्धरणानि परिसङ्ख्याविधिपरकाणि स्वीकृतानि, सः विषयः भिन्नः। किं कार्यं किं न कार्यं, नाम धर्मः कः अधर्मः कः इति विज्ञाय
मांसाहारः कर्तव्यः वा न वा एतादृशनिर्णयः भिन्नः। तदर्थं वेदः अनुसर्तव्यः। वेदे च साक्षात् वचोभिः तत्र मांसाहारादीनां निषेधः एव उक्तः वर्तते। न केवलं वेदे, अस्माकं पुराणेषु अपि, स्मृतिषु अपि, इतिहासग्रन्थेषु अपि। अस्तु, पस्पशान्निके प्रपञ्चितं तदाह इत्यसिद्धत्वादिति, नाम मूले उक्तमेव खलु। इत्यसिद्धत्वात् एत्वम् ऐस्त्वं जन इति। तर्हि एतावता किम् आयातम्? एतावता तदेव आयातं, नाम राजभ्यां राजभ्यः इत्यादिषु क्रमशः सुपि च अतोभिस ऐस् किञ्च बहुवचने झल्येत इति इमे विधयः न प्रवर्तन्ते, यतोहि एते प्रकृतसूत्रे न परिगणिताः वर्तन्ते। अतः अत्र नलोपः यः वर्तते सः असिद्धः एव वर्तते। यतोहि अत्र सर्वत्रापि नैव एते विधयः अत्र परिगणिताः सन्ति। सत्यं सत्यं, यथा सुब्विधिः अस्ति खलु, सर्वत्र प्रथमा एव विधिः वर्तते सुब्विधिः। अतः मया पङ्क्तौ कश्चन दोषः उक्तः, तं परिष्कुर्वन्तु। नाम एते विधयः, नाम सर्वत्र सुब्विधिः वर्तते, सः सुब्विधिः अत्र परिगणितः एव वर्तते। अतः नलोपः अत्र असिद्धः एव, नाम न जातः वर्तते, अस्ति एव। एतेषां दृष्टौ नलोपः तत्र अस्त्येव। अतः तत्र एते विधयः न प्रवर्तन्ते, अपेक्षितानि च रूपाणि लप्स्यन्ते। ये तु सवर्णदीर्घादयः अत्र न परिगणिताः, तत्र तु नलोपः सिद्धः एव, यथा राजाश्वः, दण्डश्वः इत्यादयः। समीचीनम्। अधुना नाम मूले तु अग्रे राजभ्यां, राजभिः, राज्ञे, नाम राजन् शब्दस्य अन्यानि यानि रूपाणि सम्भवन्ति, तेषां रूपाणां सिद्धिविषये चर्चा कृता वर्तते। परन्तु तत्र ततः अपि पूर्वं केचन विषयाः उद्ग्रन्थस्थाः व्याख्यात्रा अत्र उपस्थाप्यमानाः वर्तन्ते। विषयः अस्माभिः अवगतः, किं साधनीयं वर्तते इत्यपि अवगतम्। अतः अवगतं विषयं किञ्चित् आलोडनाय किञ्चित् वयमपि व्याख्यात्रा सह उद्ग्रन्थं प्रविशामः। कीदृशाः विचाराः सम्भवन्ति उद्ग्रन्थे, कथं पूर्वपक्षाः इतोपि अग्रे भवितुम् अर्हन्ति इति पश्यामः। यद्यपि मूलविषयः एतावता स्पष्टः वर्तते, इतः अग्रे श्रोतव्यं तावदेव। अवगन्तुं यत्नः कर्तव्यः, नावगम्यते चेदपि तत् चिन्ता नास्ति, चिन्तायाः विषयः नास्ति। अस्तु, इदानीं शब्देन्दुशेखरग्रन्थस्य केचन विचाराः पश्यामः, के सन्ति ते विचाराः इति। कथयति, ननु इत्यतः अवलोक्यताम्। दण्डिष्वित्यत्र कश्चन प्रयोगः वर्तते, दण्डिषु इत्यत्र, नाम अस्मिन् प्रयोगे अत्र मूलशब्दः कः भवति? दण्डिन्, नकारान्तः शब्दः। सप्तमी विभक्तिः वर्तते, बहुवचनञ्च वर्तते। दण्डिन्सु, नकारः यः वर्तते तस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपः भवति। दण्डिसु इत्यवस्थायाम् आदेशप्रत्ययोः इत्यनेन सूत्रेण सु इत्यत्र यः सकारः, तस्य सकारस्य षत्वञ्च भवति। समीचीनं। दण्डिषु इति प्रयोगः सिद्धः भवति। अत्रैव विचारः वर्तते। अस्तु, पश्यामः। ननु दण्डिषु इत्यत्र नलोपे कृते इणः परत्वात्, इणसः कः? दण्डिन् इत्यत्र डकारात् परतः विद्यमानः इकारः।
इणः परत्वात् सस्य षत्वम् इति स्थितिः, नाम सकारः यः वर्तते तस्य षत्वं भवति इति स्थितिः। अधुनैव अस्माभिः तस्य रूपसिद्धिः उक्ता अपि अस्माभिः श्रुता च। कथयति अत्र षत्वविधेः सुभाश्रयविधित्वात्, नाम प्रकृते यत् षत्वं वर्तते, केन विहितं षत्वम्, आदेशप्रत्ययोः तस्य अर्थः कः इति वयं जानीमः। पूर्वमस्माभिः पठितं वर्तते। इणकवर्गाभ्यां परतः विद्यमानस्य आदेशभूतसकारस्य अथवा प्रत्ययावयवस्य सकारस्य षत्वं भवति इति पूर्वमस्माभिः उक्तं वर्तते। कथयति तत्र षत्वविधेः सुभाश्रयविधित्वात्, नाम दण्डिन् इत्यस्मात् परतः सुप् इति प्रत्ययः सप्तमी बहुवचने, तस्य सकारस्य षत्वं विधीयते। नाम सः कश्चन सुप्, अतः सुपः आश्रयम् आदाय तत्र विद्यमानः यः तस्य अवयवभूतः सकारः उकारात् पूर्वं विद्यमानः, तस्य षत्वं विधीयते। अतः सुपः आश्रयः अत्र स्वीक्रियमाणः वर्तते इति कृत्वा सुभाश्रयविधिः अस्ति एव खलु। कथयति सुभाश्रयविधित्वात् तत्र कर्तव्ये नलोपस्य असिद्धत्वात्, नाम तत्र कर्तव्ये नाम तत्र षत्वे कर्तव्ये नलोपस्य असिद्धत्वात्, नाम नलोपः यः वर्तते, नलोपः प्रातिपदिकान्तस्य इत्यनेन यः नकारस्य लोपः कृतः तस्य असिद्धत्वात्। कथम् असिद्धत्वं? यतः सुभाश्रयविधिः यत्र वर्तते, सुविधिः च नलोपः सुपस्वरसंज्ञातौ विधिषु इत्यत्र प्रथमतया एव परिगणितः मानव। नलोपः सुप्स्वरस्, तत्र सुविधिः सुविधौ इत्युक्तं खलु। कथयति असिद्धत्वात् कथं षत्वम् इति पूर्वपक्षः वर्तते। नाम यथा राजभ्याम् इत्यादिषु नलोपः असिद्धः इत्युक्तं, तत्र नलोपः न सिद्धः, नाम न जातः वर्तते, नकारः तत्र अस्ति एव, तर्हि प्रकृतेपि नलोपः न सिद्धः। तथा चेत् आदेशप्रत्यययोः इत्यस्य कृते इणः परतः सुपः सकारो न लभ्यते, नकारः मध्ये लभ्यते। एवं खलु नलोपस्य असिद्धत्वात्। तर्हि नकारः यदि तत्र लब्धः तर्हि षत्वं कथं? तर्हि तत्र तु नकारव्यवधानं वर्तते, तर्हि तत्र तु षत्वं न वक्तव्यं वा न वा? तत्र तु तर्हि दण्डिसु इत्येव वक्तव्यं वा न वा? तत्र इति चेत्, नाम इति यदि भवान् आक्षिपति पूर्वपक्षी, मयिवं तथा मा चिन्त्यताम्, एवं मास्तु, तर्हि किमर्थम् एवं न इति प्रश्नः तु जायते खलु। पूर्वपक्षः अस्माभिः अवगतः वर्तते, सः कम् आक्षेपं कृतवान् अस्ति इति अस्माभिः अवगतं वर्तते सम्यक्। तर्हि प्रकृते सुविध्याश्रयत्वात्, नलोपस्य असिद्धत्वात्, नकारस्य तत्र सत्वात् षत्वं कथम् इति चेत् श्रूयतां भवता यदा क्षिप्तं तथा अत्र नास्ति वस्तुतः, अत्र षत्वं भवत्येव। कथं तदग्रे उच्यते। न हि षत्वविधिः सुविधिः, नाम आदौ भोः भवता इदं ज्ञातव्यं वर्तते, यदयं षत्वविधिः यः वर्तते सः षत्वविधिः सुविधिः अस्ति वा न वा इति। एवं खलु अयं षत्वविधिः सुविधिरेव नास्ति भोः। कुतः? कथयति
सुप्त्वं तद्व्याप्य धर्मं वा पुरस्कृत्य प्रवर्तमानः विधिः सुविधिः इह विवक्षितः। नाम सुप्तं पुरस्कृत्य प्रवर्तेत अथवा तद्व्याप्य धर्मं वा पुरस्कृत्य प्रवर्तेत। नाम सुप्तमेव अपेक्षितम् अथवा सुप्तधर्मः एव अपेक्षितः सर्वत्र वा न वा पुरस्कृत्य प्रवर्तमानः विधिः सुविधिः। नाम सः सुविधिः सः एव अत्र सुविधिः इति उच्यते। यथा सुपि च न्यायादौ सुपि परतः अतो भिस ऐस् भिस सुप् वर्तते तस्य स्थाने षत्वं भवति। बहुवचने झल्येत् झलादि सुप् परतः अपेक्षितः। अथवा तदेव तद्व्याप्य धर्मं वा पुरस्कृत्य प्रवर्तमानः विधिः सुविधिः भवति। सः तादृशः विधिः सुविधिः अत्र विवक्षितः वर्तते। न च षत्वविधिस्तथा। षत्वविधिस्तु तथा नास्ति भोः। एवं खलु षत्वविधिः तस्य सूत्रार्थं भवान् पश्यति यदि तद् एवं न कथयति यत् सुपः एव यः सुप् इति यः प्रत्ययः वर्तते तस्य प्रत्ययस्य एव सकारः यः वर्तते तस्य एव षत्वं करिष्यामि न। तेन तु किमुक्तं प्रत्ययावयवभूतः यः सकारः तस्य षत्वं भवति वा न वा। तेन एवं नोक्तं यत् कीदृशः प्रत्ययः एवं किल। कीदृशः प्रत्ययः नाम सुप्रत्ययः एव भवतु इति नोक्तं तेन आदेशप्रत्ययोः इत्यनेन वा न वा। यदि तु सुपः एव यः नाम प्रत्ययस्य सुप् प्रत्ययः सुप् यः प्रत्ययः तस्य एव यः सकारः तस्य एव षत्वं भवति इति यदि उच्येत तर्हि क्वचित् प्रत्ययान्तरं यदि स्यात् परतः यः सुप् नास्ति तर्हि तु षत्वं न स्यादेव। परन्तु एवं सूत्रेण नोच्यते। सूत्रेण तु विषयद्वयमेव उच्यते। कस्यचन षकारस्य स्थाने आदेशत्वेन आगतः यः वर्तते सकारः तस्य सकारस्य षत्वं भवति। अपि च यः कोऽपि प्रत्ययः तत्र सुप्रत्ययः एव मम अपेक्षितः इति नास्ति। यः कोऽपि प्रत्ययः तस्य अवयवभूतः यदि कश्चन सकारः वर्तते तस्य सकारस्य षत्वं भवति इति तेन उच्यते। अतः अयं षत्वविधिः प्रकृते सुप्रत्ययः लब्धः वर्तते तस्य अवयवभूतः वर्तते सकारः तस्य षत्वम् एषः करिष्यति। परन्तु मह्यं सुप् इति नाम सुवौजस् इत्यतः आरभ्य सुप् इति प्रत्ययं यावत् यः वर्तते ये प्रत्ययाः वर्तन्ते तेषां यदि कश्चन सकारः वर्तते तस्य सकारस्य एव अहं षत्वं करिष्यामि इति अर्थः अस्ति वा तस्य आदेशप्रत्ययोः इत्यस्य न तथा नास्ति। अतः षत्वविधानाय अस्मै आदेशप्रत्यययोः इत्यस्मै सूत्राय तत्र सुपः एव सकारः अपेक्षितः इति नास्ति। अतः अयं सुभाश्रयविधिः नास्ति। नाम षत्वविधिः यः वर्तते सः सुभाश्रयविधिः सुविधिर्वा नास्ति। अतः कथयति अग्रे अतस्तत्र नलोपस्य सिद्धत्वम् अस्त्येवेति षत्वं निर्बाधम्। अतः परिगणितेषु विधिषु षत्वविधिः नास्ति अतः कृत्वा नलोपस्य सिद्धत्वम् अस्ति एव। नाम नलोपः तत्र सिद्ध एव। सिद्धश्चेत् नकारः मध्ये नास्ति चेत् आदेशप्रत्ययोः इत्यनेन तत्र षत्वं कर्तुं शक्यत एव। अतः तत्र दण्डिषु
इत्यत्र षत्वं भवत्येव। समीचीनम् इति तस्य एकं समाधानम् उक्तम्। अपि च प्रकारान्तरेणापि नाम पूर्वपक्षी यदि कथयेत् न भवतु नाम षत्वविधिः सुपः अपेक्षां न करोति, परन्तु प्रकृते तु परतः सुप्रत्ययः एव अस्ति, तस्य कथञ्चित् सुपः एव अवयवः अत्र लब्धः वर्तते, अतः प्रकृते तु सुभाश्रयम् आदाय एव अत्र षत्वविधिः प्रवर्तते इत्येव अहम् अङ्गीकरोमि। सूत्रार्थे नोक्तं चेत् भवतु नाम, परन्तु प्रकृते तादृशं स्थलम् उपस्थितं वर्तते यत्र सुपः प्रत्ययः सुप् इति, नाम सुप्रत्याहारे विद्यमानः प्रत्ययः सुप् इति, तस्य अवयवः सकारः, तमाश्रित्य षत्वमत्र प्रवर्त्स्यति। नाम तस्य सकारस्य सुप्रत्ययस्य यः सकारः तस्य षत्वं प्रवर्त्स्यति, अतः प्रकृते सुविधिरेव वर्तते। अहं तु तथैव वदामि। अस्तु, भवान् तथापि वदति चेदपि शृणोतु तर्हि। यद्यपि तथा नास्ति, अस्माभिः बहु बोधितमेव भवतः कृते, तथापि भवान् अङ्गीकुर्वन् अस्ति तर्हि तत्रापि उपायं शृणोतु तर्हि। एकस्मै क्षणाय अङ्गीकुर्मः। सुभाश्रयविधिः अस्ति अत्र, भवान् यथा भवतः तोषाय अङ्गीकुर्मः, परन्तु तथापि अत्र षत्वस्य अप्रवृत्तिः तु न भवति, षत्वं भवत्येव। कुतः कथयति अग्रे। अस्तु वा षत्वविधिरपि सुविधिः। नाम अयं षत्वविधिः यः वर्तते सः सुविधिः अस्तु, अङ्गीकुर्मः, तथापि तस्मिन् कर्तव्ये, नाम षत्वविधौ कर्तव्ये न लोपस्य असिद्धत्वं न भवत्येव। नाम न लोपस्य असिद्धत्वं न भवति, सिद्धत्वमेव भवति। कुतः तदग्रे उच्यते, युक्त्या प्रतिपाद्यते। किं तदसिद्धत्वं हि किं पूर्वत्रासिद्धम् इत्यनेन आपद्यते उत न लोपः सुप्सुरसंज्ञा इत्यनेन एव। एवं खलु तत्र उच्यते किम् आक्षिप्तं, नाम तत्र नाम षत्वविधिः सुविधिः अस्तु, तथापि अत्र न लोपस्य असिद्धत्वं न भवत्येव। नाम न लोपः तथापि सिद्धः एव भवति। तर्हि तत्र असिद्धत्वं वक्तव्यं खलु, केन? पूर्वत्रासिद्धम् अथवा न लोपः सुप्सुरसंज्ञातो विधिषु इति तदेव अत्र उच्यते। तद् असिद्धत्वं हि पूर्वत्रासिद्धम् इत्यनेन आपाद्यते उत न लोपः सुप्सुरसंज्ञा इत्यनेन एव। प्रश्नः, एषः प्रश्नः पृच्छ्यते तस्य कृते। नाम तत्र तदसिद्धत्वं न लोपस्य असिद्धत्वं, नाम न लोपः न जातः वर्तते, नकारव्यवधानम् अस्ति एव, सुभाश्रयविधिः मया अङ्गीकृतः वर्तते। अस्तु, तर्हि तद् असिद्धत्वं किं? तद् असिद्धत्वं हि किं पूर्वत्र असिद्धम् इत्यनेन आपाद्यते, नाम एतेन तत्र प्रतिपाद्यते, उत न लोपः सुप्सुरसंज्ञातो विधिषु इत्यनेन। न तावदाद्यः, नाम अत्र विषयद्वयम् उक्तं, पूर्वत्रासिद्धम् इत्यनेन वा अथवा न लोपः सुप्सुरसंज्ञातो विधिषु इत्यनेन वा। तत्र प्रथमः विषयः पूर्वत्रासिद्धं न तावदाद्यः, तेन अत्र असिद्धत्वं वक्तुं न शक्यते। कुतः? पश्यन्तु, न लोपविधेः षत्वविध्यपेक्षया पूर्वत्वेन तस्य षत्वे कर्तव्ये असिद्धत्वासम्भवात्। पश्यन्तु, न लोपविधिः क्वा अस्ति अष्टाध्याय्याम्? अष्टमाध्यायस्य द्वितीयपादस्य सप्तमं सूत्रं वर्तते, न लोपः प्रातिपदिकान्तस्य। षत्वविधिः क्वा अस्ति अष्टाध्याय्याम्? अष्टमाध्यायस्य तृतीयपादस्य ऊनषष्टितमं सूत्रं भवति। किम्? आदेशप्रत्यययोः। तर्हि पूर्वशास्त्रं किं वर्तते? न लोपः प्रातिपदिकान्तस्य। परशास्त्रं किं वर्तते? आदेशप्रत्यययोः। तदेव कथयति। पश्यन्तु, न लोपविधेः षत्वविध्यपेक्षया पूर्वत्वेन तस्य षत्वे कर्तव्ये।
तस्य नाम तस्य कस्य षत्वविधेः षत्वे कर्तव्ये असिद्धत्व असम्भवात् नाम असिद्धत्वस्य असम्भवः भवति। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वम् एवं खलु। अतः प्रकृते परशास्त्रस्य असिद्धत्वं वर्तते। परशास्त्रस्य प्रकृते नाम नलोपः प्रातिपदिकान्तस्य इत्यस्य दृष्टौ त्रिपाद्यमपि पूर्वं प्रति परशास्त्रम् असिद्धत्वम् इत्युच्यते खलु। परशास्त्रस्य असिद्धत्वम् इति नाम परशास्त्रम् अस्ति एव नहि। तर्हि तत्र उच्यते पूर्वत्वेन नाम नलोपविधिः पूर्वत्वेन तिष्ठति तत्र। तस्य षत्वे कर्तव्ये असिद्धत्व असम्भवात् नाम नलोपस्य असिद्धत्वस्य अत्र असम्भवः भवति। यतोहि नलोपः प्रातिपदिकान्तस्य इत्यस्य दृष्टौ षत्वम् असिद्धं वर्तते, परन्तु षत्वस्य दृष्टौ नलोपः असिद्धः वर्तते इति तु नास्ति खलु। सपादसप्ताध्यायीं प्रति यथा त्रिपादी असिद्धः भवति, परन्तु त्रिपाद्याः दृष्टौ सपादसप्ताध्यायी तु सिद्धः एव अस्ति। एवमेव त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं, परन्तु परशास्त्रं प्रति पूर्वशास्त्रं तु सिद्धमेव अस्ति। अतः षत्वविधिः अत्र नलोपविधिं जानाति एव। अतः पूर्वत्र असिद्धम् इत्यनेन भवता नलोपस्य असिद्धत्वं वक्तुं न शक्यते। नलोपः सिद्धः एव अस्ति। अस्तु, इदानीम् आगच्छतु द्वितीयं पक्षं प्रति। न द्वितीयः असिद्धत्वमेव भवता वक्तव्यं खलु। पूर्वत्र असिद्धम् इत्यनेन वा नलोपः सुप्सुरसंज्ञातु विधिषु इत्यनेन वा इति आभ्यां द्वाभ्यामेव भवता खलु वक्तव्यं। तर्हि इदानीं द्वितीयं प्रति आगच्छतु। कथयति न द्वितीयः, द्वितीयोऽपि न प्रवर्तते। कुतः कथयति। नलोपः सुप्सुरसंज्ञा अपि च इदं च सूत्रं क्व वर्तते इत्यपि वयं जानीमः। अष्टमाध्यायस्य द्वितीयपादस्य द्वितीयं सूत्रं वर्तते। एवं खलु। यद्यपि इदं सूत्रं नलोपविधेः पूर्वं वर्तते, नलोपविधिः परतः वर्तते। यतः तस्मिन्नेव पादे सप्तमं सूत्रं नलोपः प्रातिपदिकान्तस्य इदं सूत्रं पूर्वं वर्तते। तथापि श्रूयतां, तथापि न तत्र नाम तेन अत्र नलोपस्य असिद्धत्वं वक्तुं न शक्यते। कुतः कथयति। नलोपः सुप्सुरसंज्ञातु विधिषु इत्यनेन हि राजभ्याम् इत्यादौ नलोपस्य असिद्धत्वम् अपूर्वं न विधीयते। एवं खलु। नाम क्षन्तव्यः नाम राजभ्याम् इत्यत्र न विद्यते पूर्वं यस्य अपूर्वं नाम राजभ्याम् इत्यादौ नलोपस्य असिद्धत्वम् अपूर्वं न विधीयते। नाम अत्र असिद्धत्वम् एतावता केनापि नोक्तम्, अतः एतेन एव अत्र असिद्धत्वं वक्तव्यम् इति नास्ति। अपूर्वं न विधीयते, किन्तु पूर्वत्रासिद्धम् इत्यनेन प्राप्तमेव नियमार्थं पुनर्विधीयते। एवं खलु। तेन प्राप्तं, परन्तु तत्र कश्चन नियमः कर्तव्यः। अतः पुनः नलोपः सुप्सुरसंज्ञातु विधिषु इत्यनेन तत्र विधीयते। कथयति क्व राजभ्याम् इत्यादौ। अग्रे कथयति राजाश्वः इत्यादौ सुप्स्वरसंज्ञातुः विधिः भिन्नसवर्णदीर्घादिविधिसिद्धये। किमर्थं पुनः विधीयते। अर्थात् राजाश्वः दण्ड्यश्वः इत्यत्र यत्र सुप्स्वरसंज्ञातुकविधयः न सन्ति तद्भिन्नाः विधयः सवर्णदीर्घयणादिविधयः ये वर्तन्ते तत्र तेषां विधीनां प्रवर्तनं भवतु। एतदर्थं खलु नलोपः सुप्स्वरसंज्ञातुकविधिषु। अतः एतेन अत्र अपूर्वः कोऽपि विधयः न विधीयते, विहितस्य विधेः एव नियमनं क्रियते। सम्यक् कथयति अग्रे। दण्डिषु इत्यत्र तु नलोपस्य असिद्धत्वं पूर्वत्रासिद्धम् इत्यनेन प्राप्तम्। एवं खलु। नाम दण्डेषु इत्यत्र नलोपस्य असिद्धत्वं यद् वर्तते, नलोपः असिद्धः न सिद्धः असिद्धः नाम न जातः वर्तते। असिद्धत्वं पूर्वत्रासिद्धम् इत्यनेन प्राप्तं न भवति
एवं खलु कुतः तस्य न लोपः सुपसर्जनात् विदुषिति सूत्रविषयत्वं न सम्भवति तस्य नाम कस्य तत्र न लोपस्य असिद्धत्वस्य तदेव कथयति खलु पुनः अवलोक्यताम् दण्डिषु इत्यत्र तु न लोपस्य असिद्धत्वं पूर्वत्र असिद्धम् इत्यनेन प्राप्तमेव न भवति भोः एवं खलु इति तस्य नाम न लोपस्य असिद्धत्वस्य अपि च कथं न प्राप्तं भवति इत्युक्तमेव तस्य नाम न लोपस्य असिद्धत्वस्य न लोपः सुपसर्जसंज्ञातो विधिषु इति सूत्रविषयत्वं न सम्भवति एवं खलु यतः अपूर्वः विधिः नास्ति एषः कः न लोपः सुपसर्जसंज्ञातो विधिषु परन्तु पूर्वत्र सिद्धम् इत्यनेन यः विधिः पूर्वः विहितः वर्तते तत्रैव नियमनं कर्तुम् अयं न लोपः सुपसर्जसंज्ञातो विधिषु इति विधिः क्रियते आम् यदि तत्र पूर्वत्रासिद्धम् इत्यनेन आदौ एव तत्र दण्डिषु इत्यत्रापि तत्र न लोपस्य असिद्धत्वम् उक्तम् अभूत् अपूर्वः विधिः एषः अभविष्यत् तदा प्रकृते आगत्य न लोपसुपसर्जनातो विधिषु इत्यस्य प्रवृत्तिः वक्तुं शक्यते स्म अन्यथा न तदेव कथयति अन्यथा सुविधौ इत्यनेन दण्डिषु इत्यादौ षत्वे कर्तव्ये न लोप असिद्धत्वम् अपूर्वं विधीयेत एवं खलु न लोपस्य असिद्धत्वं यदस्ति तद् अपूर्वं विधीयेत परन्तु तथा तु अत्र स्थितिः नास्ति कथयति राजभ्याम् इत्यादौ तु दीर्घादौ कर्तव्ये सिद्धम् एव नियमार्थं विधीयते इति विधिवैरूप्यम् आपद्येत विधेः वैरूप्यत्वम् अत्र सम्भवेत् परन्तु विधिवैरूप्यम् अत्र नास्ति नाम नूतनः विधिः अयं नारब्धः वर्तते यः कोऽपि अयं तु पूर्वत्र सिद्धम् इति विधेः एव नियामकः विधिः अत्र उक्तः वर्तते तस्मात् किं कथयति तस्मात् दण्डिषु इत्यादौ षत्वे कर्तव्ये न लोपस्य असिद्धत्वाभावात् नाम न लोपस्य असिद्धत्वस्य अभावः वर्तते अर्थात् न लोपः तत्र सिद्धः एव वर्तते न लोपस्य सत्वात् नाम न लोपः तत्र विद्यते एव इणः परत्वानपायात् नाम इणः परत्वात् अस्य तत्र सुपः सकारस्य अपायः कर्तुं न शक्यते अनपायात् न अपायः अनपायात् षत्वं निर्बाधं नाम षत्वम् अत्र निर्बाधं निर्गता बाधा यस्मात् इति शब्देन्दुशेखरे प्रपञ्चितं नाम अत्र षत्वं भवितुम् अर्हत्येव भोः अतः यदि भवान् अत्र सुविधिम् इति पश्यन् अस्ति चेदपि अत्र आभिः युक्तिभिः षत्वं भवितुम् अर्हत्येव इति शब्देन्दुशेखरे नागेशभट्टेन तत्र विचारः विमर्शः कृतः वर्तते वस्तुतः एतं विषयं वयम् अवगन्तुमपि शक्नुमः यतोहि एतद्विचारसम्बद्धाः अन्ये सर्वेपि विचाराः अस्माभिः पठिताः वर्तन्ते सुष्ठु ज्ञाताः वर्तन्ते सम्यक् यद्यपि तदेव बुद्धिश्रमः तु अस्ति एव परन्तु एकैकोऽपि विषयः पूर्वादारभ्य सम्यक् श्रुतः तर्हि अवश्यं तत्र स्पष्टीकरणं भवति एतेन व्याख्याता अस्माकम् उद्ग्रन्थे पङ्क्तिसमन्वयेन बुद्धेः निर्माणमपि करोति इत्यपि अस्य व्याख्यातुः वैशिष्ट्यं वर्तते अतिरिक्तम् अपेक्षितस्थले यत्र भवति तत्रैव कथयति यद्यपि मूलसम्बद्धमेव तथापि मूले नोक्तः विचारः एषः अतः अतिरिक्तमिति भाति परन्तु उपकारकः तु भवत्येव
अस्तु, अत्र सन्ति अन्येपि विचाराः। सुविधौ इत्यत्र कानि उदाहरणानि सम्भवन्ति इति अग्रे द्रष्टव्यं वर्तते। तत्सर्वम् अग्रिमे पाठे सम्पत्स्यते। मङ्गलं मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 18 पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।